येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै वाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. We'll directly go to the पाठ. Rihan? राम राम रमण्ण। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमे पादे द्वितीयो भागः। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादे द्वितीयो भागः। प्रथमपादे और प्रथमे पादे. It is not प्रथमः पादे. अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमे पादे द्वितीयो भागः। मासाद्वयसि यत्खञौ मासाद्वयसि यत्खञौ मासाद्वयसि यत्खञौ द्विगोद्यप् द्विगोर्यप् द्विगोर्यप् षण्मासाण्यच्च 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 अवयसि ठंश्च अवयसि ठंश्च अवयसि ठंश्च समायाः खः समायाः खः समायाः खः द्विगोर्वा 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 रात्र्यः संवत्सराच्च रात्र्यः संवत्सराच्च रात्र्यः संवत्सराच्च वर्षाल्लुक्च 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 चित्तवति नित्यम् चित्तवति नित्यं चित्तवति नित्यं षष्टिकाः षष्टिरात्रेण पच्यन्ते षष्टिकाः षष्टिरात्रेण पच्यन्ते षष्टिकाः षष्टिरात्रेण पच्यन्ते वत्सरान्ताच्छन्दसि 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 सम्परिपूत् ओके सम्परिपूर्वात् खच सम्परिपूर्वात् खच सम्परिपूर्वात् खच तेन परिचय्य लभ्यकार्यसुकरम् तेन परिजय्य लभ्यकार्यसुकरम् तेन परिजय्य लभ्यकार्यसुकरम् तदस्य ब्रह्मचर्यम् तदस्य ब्रह्मचर्यम् तदस्य ब्रह्मचर्यम् तस्य च दक्षिणायज्ञाख्येभ्यः तस्य च दक्षिणायज्ञाख्येभ्यः तस्य च दक्षिणायज्ञाख्येभ्यः तत्र च दीयते कार्यम् भववत् तत्र च दीयते कार्यं भववत् तत्र च दीयते कार्यं भववत् व्युष्टादिभ्योऽण् व्युष्टादिभ्योऽण् तेन यथा कथा च हस्ताभ्यान्नयतौ तेन यथा कथा च हस्ताभ्यान्नयतौ तेन यथा कथा च हस्ताभ्यान्नयतौ सम्पादिनि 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 कर्मवेषाद्यत् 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 तस्मै प्रभवति सन्तापादिभ्यः तस्मै प्रभवति सन्तापादिभ्यः तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च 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 कर्मण उकञ् कर्मण उकञ् कर्मण उकञ्
समयस्तदस्य प्राप्तम् समयस्तदस्य प्राप्तम् समयस्तदस्य प्राप्तम् ऋतो ऋतोरण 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 छन्दसि घस् छन्दसि घस् छन्दसि घस् कालाद्यत् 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 प्रकृष्टे ठञ् प्रकृष्टे ठञ् प्रकृष्टे ठञ् प्रयोजनम् प्रयोजनं प्रयोजनं विशाखाषाढादण्ड्मन्थदण्डयोः विशाखाषाढादण्मन्थदण्डयोः विशाखाषाढादण्मन्थदण्डयोः अनुप्रवचनादिभ्यश्चः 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 समापनात् सपूर्वपदात् समापनात् सपूर्वपदात् समापनात् सपूर्वपदात् ऐकाकारिकट्चौरे ऐकागारिकट्चौरे ऐकागारिकट्चौरे आकालिकडाद्यन्तवचने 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 तेन तुल्यं क्रिया चेद्वतिः तेन तुल्यं क्रिया चेद्वतिः तेन तुल्यं क्रिया चेद्वतिः तत्र तस्येव तत्र तस्येव तदर्हम् तदर्हम् उपसर्गाच्छन्दसि धात्वत्थे उपसर्गाच्छन्दसि धात्वर्थे उपसर्गाच्छन्दसि धात्वर्थे तस्य भावस्त्वतलौ तस्य भावस्त्वतलौ आचत्वात् आचत्वात् ननञ्पूर्वात् तत्पुरुषादचतुर ननञ्पूर्वात् तत्पुरुषादच अचतुर ननञ्पूर्वात् तत्पुरुषादचतुर सङ्गतलवणवटयुधकतरसलसेभ्यः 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 ननङ्पूर्वात् तत्पुरुषादसङ्गतलवणवटयुधकतरसलसेभ्यः ननञ्पूर्वात् तत्पुरुषादचतुरसङ्गतलवणवटयुधकतरसलसेभ्यः ननञ्पूर्वात् तत्पुरुषादचतुरसङ्गतलवणवटयुधकतरसलसेभ्यः पृथ्वादिभ्य इम निज्वा पृथ्वादिभ्य इम निज्वा वर्णदृढादिभ्यः ष्यञ्च वर्णदृढादिभ्यः गुणवचनब्राह्मणादिभ्यः कर्मणि च गुणवचनब्राह्मणादिभ्यः कर्मणि च स्तेनाद्यन्नलोपश्च स्तेनाद्यन्नलोपश्च सख्युत्यः सख्युर्यः कपिज्ञात्योद्धक् कपिज्ञात्योढक् पत् पत्यन्तपुरोहितादिभ्यो यक् पत्यन्तपुरोहितादिभ्यो यक्
पत्यन्तपुरोहितादिभ्यो यक् प्राणभृज्जातिवजो वचनोद्गात्रादिभ्योऽन्य प्रा- प्राणभृज्जातिवयो वचनोद्गात्रादिभ्योऽन्य प्राणभृज्जातिवयो वचनोद्गात्रादिभ्योऽन्य हायनान्तयुवादिभ्योऽन् हायनान्तयुवादिभ्योऽन् इगन्ताच्च लघुपूर्वात् इगन्ताच्च लघुपूर्वात् योपधात् गुरूपोत्तमाद्वुञ् योपधाद्गुरूपोत्तमाद्वुञ् द्वन्द्वमनोज्ञादिभ्यश्च द्वन्द्वमनोज्ञादिभ्यश्च गोत्रचरणाच्छ्लाघात्याकारतदवेतेषु गोत्रचरणाच्छ्लाघात्यकारातदवेतेषु होत्राभ्यश्चः होत्राभ्यश्चः ब्रह्मणस्त्वः ब्रह्मणस्त्वः प्राक्रीताच्छताच्च सर्वभूमि प्राक्रीताच्छताच्च सर्वभूमि सप्तनोऽन्मासात् तस्मै प्रभवति सप्तनोऽन्मासात् तस्मै प्रभवति ननञ् पूर्वात् षोडश ननञ् पूर्वात् षोडश अत्र दोषः वर्तते षोडश तत्र तालव्यषकारः वर्तते षोडश इति नास्ति षोडश शिव शङ्कर शिव अस्तु प्राक्रीताच्छताच्च सर्वभूमि सप्तनोऽन्मासात् तस्मै प्रभवति ननञ् पूर्वात् षोडश प्राक्रीताच्छताच्च सर्वभूमि सप्तनोऽन्मासात् तस्मै प्रभवति ननञ् पूर्वात् षोडश प्राक्रीताच्छताच्च सर्वभूमि सप्तनोऽन्मासात् तस्मै प्रभवति ननञ् पूर्वात् षोडश इति पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः उत्तमं धन्यवादाः आचार्य अधुना पञ्चाशीति पञ्चाशीतिः अत्र पुस्तके सभायाः कः इति अस्ति तदेव ह्यः अपि तत्र महोदयैः उक्तं किल तत्र समायाः इति अत्र अस्ति प्रायशः तत्र उट्टङ्कनदोषः अस्तु There's a धन्यवादः printing mistake. So in the audio also it says Samayah Kah. I think you couldn't hear the audio. Just a second. I will now show. I will just play it so that you can also hear it.
समायाः खः समायाः खः समायाः खः. Were you able to hear, Bhagalakshmi Bhagini? Yes, yes, sir. It is Sabaya, Samaya So, Kaha. बोल रहा Samaya Kaha. ma anunasika. Ma Samaya yes. kha. It is not Samaya sabha. Kaha. There is a printing mistake in the book. That's it. It is in this it is okay. Samaya Kaha. Makar. I think in the Mahodaya, Chaukamba book it is similarly, sabhaya. similarly in 134th sutra, Gotra Charanat on last end, 134. Gotra Charanat Shlaga Tatra Chakara Bhavati. Sandhi Karanat Gotra Charanat. अनन्तरं शकारस्य अपि चकारः भवति किल मृत् शकटिकम् इति भवति किल एवं तत्र गोत्रचरणात् छलागा अत्र वयं तु छकारं वदामः. We will tell like this. So this is how we will tell. That is Mahodaya in the last class, and I also just start like this. Gotra Charanat Chlagha. So automatically But this is also not wrong. I according to understand, Sanjay. but if if I tend to tell this sutra, it automatically comes as Correct. Chakara is it is easier. So Gotra okay, yes. Charanat Chlagha. Yeah, mouth It seems positioning fits Correct. chakara, but I wanted to know whether it is a dosha. No. This is not a dosha, but in the audio also, if you listen, I just play it. गोत्रचरणाच्छ्लाघा गोत्रचरणाच्छ्लाघात्याकार So there also तदवेतेषु. it is Gotra Charanat Chlagha Mahaprana. Chakara is told. Okay. Gotra Charanat Chlagha is also okay. Okay. Mahodaya, in the ashtadhyayi.com, after 137, this sutra itself changes. I am not finding this Gotra Charanat at all. It is not 137, it is 134. 134, okay. Yeah. 134, it is there, right? I am displaying it on the screen. No. I'm keeping this ashtadhyayi.com. We are also using the same, ashtadhyayi.com. In that. Is my screen visible, Venkataraman Mahodaya? Yeah. So you can see ashtadhyayi.com. The same. Okay. So it is. I think you are on the chanting, the Sutra Patha page, but there also it is. I don't think there will be a mistake. So I have gone to second pada. By mistake, I have gone to second pada. I should have been in the first pada itself. Okay. So here also it is. Here also you have the sutra. Anyway, okay. Dhanyavadah sarvebhyah. Now I will first call out the names. Then we will continue with the practice session based on the time availability. I'm extremely sorry. There was some error with the laptop, then the issue with headphone, then the internet. So because of which we started late. Okay. I will just call out the names. Request everyone to kindly turn on your videos. Sarvepi swamukham pradashyantu iti prarthayamahe. Satyamurthy Mahodaya. You are frozen. Namaste Mahodaya. श्रूयते वा? महोदय? श्रूयते. मम ध्वनिः इदानीं श्रूयते वा? इदानीं श्रूयते.
पूर्वं न श्रूयते क्षम्यताम्. इदानीं श्रूयते There's some issue with the internet. I don't know why it is getting disrupted. Satyamurthy Mahodaya, धन्यवाद. Ram Ram. Anasuya Bhagini. Mahodaya, it says your bandwidth is low. But I don't know what is the problem. Today morning itself, it was rectified and it was working. The speed is also, the internet speed is also very good. It shows it is very fast. Still, I don't know what is happening. Anyhow, Doesn't matter, Mahodaya. Anasuya Bhagini. Okay. Anasuya Bhagini अस्ति वा? नमस्ते महोदय Anasuya. नमस्ते महोदय अस्मि कुत्र अस्ति? श्रूयते Anasuya वा Bhagini. नमस्ते. श्रूयते वा श्रूयते नमस्ते. Anuradha Bhagini. Anuradha Singhi. I don't see her. Lavanya. B. Lavanya. Anuradha beginning joined, but I don't know where she's. I don't see her in the meeting now. I think she may have dropped off. Lavanya. Lavanya is not there. Balasubramaniam MP. Bharanishwari Bhagini. अस्ति वा? Bharanishwari Bhagini. आं महोदयः अस्मि. Can't see your video. Will you be able to turn on your video, Bharanishwari? यदि शक्यते, kindly turn on your video. Bhagyalakshmi M. नमस्ते महोदय अस्मि भाग्यलक्ष्मी. Bhagyalakshmi M. अस्ति वा? अस्मि महोदय. नमस्ते. नमस्ते. भारती जी. नमस्ते महोदय. नमस्कारः महोदय. भरणीश्वरी भगिनी धन्यवादाः. नमस्ते. भारती भगिनी नमस्ते. भाविनी किमानी. भाविनी भगिनी अस्ति वा? नमस्ते. नमस्ते. विश्वजित दे. I don't think he's there. चित्रा श्रीकांत भगिनी अस्ति दृष्टवान्. नमस्कारः. देवव्रत अस्ति वा? देवव्रत. सौम्या प्रशांत भगिनी. नमस्ते महोदय. नमस्ते. सौम्या प्रशांत प्रभु. Anne Mary भगिनी. I think she has not come for the past 2 classes. Anne भगिनी अस्ति वा? Okay. Geeta Krishnamurthy Bhagini, I saw her. अस्मि महोदय, अहम् अस्मि एव. धन्यवाद. सकृत वीडियो देखने लायक चेहरा नहीं है तो और नहीं किया महोदय. नहीं, आपका चेहरा तो अवश्य देखने का लायक है. हमारा भाग्य है. बाप रे, भगवान. धन्यवाद. भगवान आपको सलाम. धन्यवाद. Gills महोदय. Am I audible? Gills. Can you unmute Mahodaya? I hope. Yes. Hare Om. Mahodaya, Hari Om. Mahodaya, am I pronouncing your name properly? Yes, I recognize me. Okay. Gilles. Gills is right? Yes. Sorry? Yes. Okay. धन्यवाद. हरिलक्ष्मी भगिनी अस्ति वा? हरिलक्ष्मी. She is there. हेमावती शंकर. जवाहर महोदय. जवाहर कन्नन. जवाहर महोदय अस्ति इति मन्ये. Okay. कृष्णा मंडल. लक्ष्मी रामसुब्रमण्यन. राम महोदय अस्मि. नमस्ते. कृष्णा मंडल अस्ति. ललिता नरसिंहन. नमस्ते. नैव वेंकटरामन महोदय. I didn't call your name. No. संहिता. इदानीम् इदानीम् आगतवान् इति तद् अवगतवान्. परं भवतां नाम इतोपि न आहूतवान्. वदामि. अस्तु महोदय. अस्तु. धन्यवादः महोदय. अस्तु महोदय. लंका भगिनी. लंका सूर्यकान्तन.
Lanka Bhagini. Namaste Mahodaya. Namaste. Just a second. Namaste. ML Gupta, Manas De, Muttulakshmi Bhagini अस्ति वा? Muttulakshmi Bhagini नास्ति वा? Nalini Sampath Bhagini. I think I saw you. Yes, Mahodaya. Dhanyavad. Namaste. Your video is not. Your video is not there. Yes, it's not proper. Okay. Narasimhan Mahodaya अस्ति वा? Narasimhan Mahodaya. I think I had seen you. Okay. Nayana Pungodi Hariharan Bhagini अस्ति वा? अस्तु. प्रगति भगिनी. अस्मि महोदय नमस्ते. नमस्ते. प्रत्यभिज्ञा अनुत्तर. प्रत्यभिज्ञा. I think I see you in the meeting. Are you there? Pratyabhijna Bhagini. I see you. Okay. Pushparaj Singh. Pushparaj Singh, I don't think she is there. Tripura Sundari Bhagini. I saw you. Tripura Sundari Bhagini asti va? Am I audible? Can others confirm? Okay. Tripura Sundari. Okay. Audible. Ramakrishna Shastri Mahodaya. I saw you. Namaskara. Namaskara. Yes, Venkataraman just now we saw. Akila Bhagini. Akila Bhagini asti va? Namaste Mahodaya. Akila Bhagini. Namaste. Hari Om Astu. Mahodaya. Namaste. Tripura Sundaram Asmi. Namaste. Sagar Hegde. Sagar Hegde. Yes, sir. Namaste, sir. Namaste. Sampurnam Bhagini asti va? Sampurnam Bhagini. महोदय नमस्कार महोदय. अस्मि Namaskara. महोदय. Padmavati Bhagini, I think I saw you. Sandara Padmavati Bhagini. राम राम महोदय. Ram. अस्मि. Sharada Gopalan. अस्मि महोदय. Bhagini, but Chitram, it is full. I can't see your face properly. The light Namaste. is there. Okay. Namaste. Namaste. Saraja Bhagini. अस्मि महोदय. Shanti. Namaste. अस्मि महोदय. Sharada Rajan. Saraja. Wow, Kshamata. सारजा. Saraja. Saraja Bhagini. Namaste. Shanti Rajgopalan. Namaste, Mahodaya. Namaste. Namaskara. Sharada Devi Kalagunta. Namaskara Sharada Mahodaya. Devi. Namaste. Can you show your Namaskara Mahodaya. video shakyadeva? Namaste. Namaste. Sheetal Shah just now I saw. Shravani asti va? Shyamala Radhi Bhagini, I saw you. Namaste Shyamala Bhagini. Shailaja Venkataraman asti va? नमस्ते महोदय. राम राम. Shyamala Namaste Bhagini. Shailaja Venkataraman. Shailaja Nasti. Sneha Burla Dinagatavati. Sonia Bhagini, I think I saw you. Sonia Bhagini, Namaste. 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 Saumya CS. राम राम महोदय. Saumya CS. Can you turn on your video? Namaste Bhagini. Shri Kriti Narayana. Asti va? Shri Kriti and Narayana. Three classes they have not come. Okay. Shri Ranjini Mohan Raman Bhagini. Putra Shri हरि ओम. Ranjini Bhagini.
हरि ओम अस्मि च हरि नमस्ते नमस्ते हरि भगिनी श्रीविद्या बालकृष्ण श्रीविद्या थिंक शी हैज नॉट कम टुडे श्रीविद्या अस्ति वा सुब्बलक्ष्मी भगिनी सुब्बलक्ष्मी भगिनी सो नॉट देयर सुब्बराव महोदय नमस्ते नमस्कार महोदय सुचित्रा जे I am B. Subbarao. नमस्कार नमस्ते सुचित्रा भगिनी कुत्र अस्ति महोदय राम राम नमस्ते नमस्ते राम सुजाता भगिनी सुजाता भगिनी अस्ति वा महोदय नमस्ते सुशीला भगिनी नमस्ते सुशीला भगिनी अस्ति वा तदा दृष्टवान् ऐ थिङ्क् ऐ सॉ यू सुशीला भगिनी नमस्ते नमस्ते भगिनी नमस्ते स्वस्ति स्वस्ति देवर्षि जी नमस्ते महोदय नमस्ते हाँ नमस्ते उमा अवधानी भगिनी आई थिंक आई सॉ यू आल्सो उमा भगिनी हरि ओम हाँ नमस्ते वनजा वनजा भगिनी वनजा अस्ति वा वेंकटरामन शिवसुब्रह्मण्यम अहमस्मि वेंकटरामन शिवसुब्रह्मण्यम महोदय भवतां चित्रं दर्शनीयं कैन यू शो योर वीडियोस ओके हाँ नमस्ते महोदय नमस्ते नमस्ते वेंकटरामन यस जस्ट नाउ वी सॉ विहान विहान अपि अस्ति जीवी अय्यर महोदय विश्वनाथ अय्यर महोदय जीवी अय्यर अस्ति वा जीवी विश्वनाथ महोदय I see you in the meeting. Okay. नमस्ते महोदय नमस्ते स्क्रीन् दृश्यते वा भवतां चित्रं न दृश्यते I can't see your face इदानीं राम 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 नमस्ते नमस्ते राम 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 नमस्ते हेमा भगिनी हेमा भगिनी I saw you हेमा भगिनी अस्तु have you left anyone's name मम नामम् उक्तवान् वा महोदय आमां प्रत्यविज्ञा भगिनी I called your name I have राम राम नमस्ते महोदय have I missed anyone's name okay. They will end the class with this today we have exceeded almost 4 minutes येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः लोकाः समस्ताः सुखिनो भवन्तु next class will be in the next week coming Tuesday we will have the next class सर्वेभ्यः धन्यवादाः धन्यवादः महोदय नमस्कारः धन्यवादः नमस्ते